श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि अधिकारपरिग्रहपद्धति षष्ठी अधीष्टे पादुका सा मे यस्याः साकेतवासिभिः अनव्यव्यतिरेकाभ्याम् अन्वमीयत वैभवं मोचितस्थिर चरानयत्नतः कोसलाञ्जनपदानुपास्महें येषु कांश्चन बभूव वत्सर दैवतं दनुज वैरिपादुका साम्राज्यसम्पदिव दासजनोचिता त्वं रामेण सत्यवचस भरताय दत्ता स त्वां निवेश्य चरणावनिभद्रपीठे पृथ्वीं बुभुजे च यशो विभूतिं भोगानन्यमनसा मणिपादुके त्वं पुष्णासि हन्त भजतामनुषङ्गसिद्धान् तेनैव नूनमभवद् भरतस्य साधोः अप्रातितं तदिह राज्यमवर्जनीयं रामप्रयाणजनितं व्यपनीय शोकं रत्नास्तने स्थितवती मणिपादरक्षे पृथ्वीं निजेन यशसा विहितोत्तरीयम् एकातपत्रतिलकां भवती वितेन रामाज्ञया पर्वती परिगृह्य राज्यं रत्नासनं रघुकुलोचितमाश्रयन्ती शुद्धं पदावनि पुनर्भवती वितेने स्वातन्त्र्यलेशकलुषां भरतस्य कीर्तिं पौलस्त्यवीरवदनस्तभकावसानात् पूष्णानि दण्डकवनेष्वपचेतु मिच्छो रक्षाधुरं धृतवती मणिपादुके त्वं रामस्य मैथिलसुता सहिते प्रचारे पादावनी प्रचलचार बृन्दमध्ये भद्रासनास्तरगता भवती विरेजे आकेन दिव्यसलिले कटके सुमेरो अम्बोजनीव कलहायितहंसयूताम् माने रघुद्वहपदे मणिपादुके त्वां विन्यस्य विग्रहवतीमिव राजलक्ष्मीम् आलोलमक्षवलये भरतो जटावान् आलम्ब्य चामरम् अनन्यमनासि सेवे प्राप्ते दिवं दशरथे भरते विलक्ष्ये पर्याकुलेश वृषमुत्तरकोसलेषु त्वं चेतुपेक्षितवती क इवा भविष्यत् गोपायितुं गुहसकस्य विभोपदं तत् भ्रातुर्यदम्बविरहात् भरते विषण्णे दक्षिण्यमाश्रितवती मणिपादुके त्वम् आसीदशेषजगतां श्रवणामृतं तत् वाचालकाहलः सहं बिरुदं तदा ते राज्यं तदा दशरथादनुरामद प्राक् बिभ्राणया चरणरक्षिणि वीतकेदं तुल्याधिकारभजनेन बभूव धन्यो वंशस्वयाम्ब मनुवंशमहीपतीनाम् वर्षाणि तानि वृषलोन तपांसि तेऽपि बालो न कश्चिदपि मृत्युवशं जगाम राजे त्वमाम्ब रघुपुङ्गवपादरक्षे नैवापरं विधेयमभूत् प्रसक्तम् विश्वं त्वदाश्रितपदाम्बुजसम्भवायां यस्यां प्रतिष्ठितमिदं मणिपादरक्षे आसीदनन्यशरणा समये यतावत् सापि त्वया वसुमती विहितप्रतिष्ठा प्रायेण रामविरहव्यतितत्तदानी उत्सङ्गमाश्रितवती तव राजलक्ष्मी तामेव देवी ननुजीवयितुं जलार्द्राम् अङ्गीचकार भवति भरतोपनीतं वीरव्रतप्रणयिनी प्रथमे रघूणां
प्राप्ते चिराय भरते व्रतमासे धारं त्यक्त्वा पदावनि तदा विविधान् विहारान् एकासिकव्रतमपूर्वमवर्तयस्त्वं काकुत्स्थपादविरहप्रतिपन्नमौनां निष्पन्दतामुपगतां मणिपादरक्षे आश्वासयन्निव मुहुर्भरतस्तदानीं शीतैरविजयत चामरमौ मारुतैस्त्वां यत्र क्वचिद्विहरतोऽपि पदारविन्दं रक्ष्यं मया रघुपतेरितभावयन्त्या निःशेषमेव सहसा मणिपादरक्षे निष्कण्टकं जगदिदं विदधे भवत्या रामं त्वया विरहितं भरतं च तेन त्रातुं पदावनि तदा यदभूत्प्रतीतं रामानुजस्य तव चाम्ब जगत्समस्तं जागर्ति तेन खलु जागरणव्रतेन अन्तःपुरे परिजनैः समयोपायातैः अभ्यर्चिता भवसि या विनयोपपन्नैः सा कोसलेश्वरपदावनि भूपतीनां सङ्घट्टनं मकुटपङ्क्तिभिरन्वभूस्त्वम् प्राप्याधिकारमुचितं भुवनस्य गुप्तैः भद्रासनं भरतवन्दितमाश्रयन्त्या मध्येव तीर्णमिव माधवपादरक्षे मातस्त्वयापि महीपतीनां राजासने रघुकुलोद्वह पादरक्षे नीराजनं समभव समयोचितं ते श्लाघावशेन बहुशः परिगूढताभिः सामन्तमौलि मणिमङ्गलदीपिकाभिः पृथ्वीपतीनां युगपत्किरीटाः प्रत्यर्थिनां प्रणितुमर्तिनां च प्रापुस्तदा राघवपादरक्षे त्वदीयमास्तानिकपादपीठम् प्रणम्य रङ्गेश्वरपादरक्षे दूरोपनीतैरुपदा सभाजयन्ति स्म तदा सभायाम् उच्चैस्तरामुत्तरकोसलास्त्वाम् आपावृतद्वारमयन्त्रिताश्वं रङ्गेशपादावनि पूर्वमासीत् त्वया यदृच्छा सुखसुप्तपान्तं रामे वनस्तेऽपि पदं रघूनाम् अनन्यभक्तिर्मणिपादुके त्वाम् अभ्यर्चयन्दाशरथिर्द्वितीयः विकल्प्यमानप्रथमेन कीर्त्या वन्द्यस्वयं व्योम सदा बभूव आरण्ययोग्यं पदमस्पृशन्ति रामस्य राजर्हपदे निविष्टा आस्थाननित्यासिकया निदास्ता स्वर्गौकसां स्वैरगतेर्विघातं राजासने चेद्भवति निषण्णा रङ्गेशपादावनि तन्न चित्रम् यत्राधिरूढा क्रमशः पुरा त्वाम् उत्तंसयन्ते रघुसार्वभौम भद्रासनं चेत् परिवृत्तमासीत् देवि क्षणं दक्षिणतो मुखं ते कथं भवेत् काञ्चन पादरक्षे रामस्य रक्षो मृगया विहारः यावत् त्वया राघवपादरक्षे जिगीषिता राक्षसराजधानी मालेव तावल्लुलिता मदान्दै उद्यानशाखा मृगयूतपैस्ते महीक्षितां राघवपादरक्षे भद्रासनस्तां भवतीं स्पृशन्तः
पूर्वं तथा त्वे नियतेऽपि भूय कल्याणतामानशिरे किरीट अनिश्चितपाण्डरमातपत्रं पित्रा वितीर्णं मणिपादरक्षेत् आसीत् त्वदर्शं विधृतेन तेन छाया समग्रं भरतस्य मौलौ पादुके रघुपतौ यदृच्छया प्रस्थिते वनविहारकौतुकात् आदिराज्यमधिगम्य ते युवाम् अक्षतं वसुमतीमरक्षतं रघुवीरपदानुषङ्गमात्रात् परिबर्हेषु निवेशिता यदि त्वम् अधिकारदिने कथं पुनस्ते परिवारास्तव पादुके बभूवुः चतुष्ट्यार्थिनीनां परिषत्ते महितावशिष्टमुख्यै क्रयविक्रयपट्टनं प्रजानम् अभवत् काञ्चन पादुके तदानीं मनुजत्वतिरोहितेन शक्ये वपुषैकेन विरोधिनां निरासे अभजत् भरतादिभेदमीश स्वयमाराधयितुं पदावनि त्वां मगधाङ्गकलिङ्गवङ्मुख्यान् विमतान् रन्ध्रगवेशिनः ससैन्यान् रघुपुङ्गवपादुके विजिगे भरतशासनमुद्वहन् भवत्या अनितरवहनीयं मन्त्रिमुख्यैर्यदा तद् त्वयि विनिहितमासीत् सूर्यवंशादिराज्यं रघुपतिपदरक्षे रत्नपीठे तदानीं श्रियमिव ददृशुस्त्वां सादरं लोकपाला परिहृतदण्डकाद्वगमनं पदरक्षणी तत् परिणतविश्वसम्पदुभ्यां युवयोर्द्वितीयं रघुपतिरत्नपीठमधिरुह्य तदा विदये व्यपगतवैरिभूपनिनिलयं वसुधावलयं प्राप्तोदया तदानीं किमपि तस्मतन्निराकरोद्भवति तनुरिव मनुकुलजनुषां प्रसवित्री रत्नपादुके सवितुः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।